अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अधुना प्रमुखवार्ताः। ट्रम्प इत्यमुना ईरान देशाय होर्मुज़ पोतीयमार्गस्य उद्घाटनाय मंगलवारस्य रात्रिकालस्य 8:00 प्रदत्तः नियतान्तिमसमयः। अतः प्राक् असौ ओवल इति कार्यालये सशस्त्रबलेन सह अपि कुर्यात् सञ्चारसमुपवेशनम्। IRGC इत्येतेन कथितं यत् संयुक्तराज्य अमेरिका इस्राएल इत्येतयोः कृते पूर्वसदृशः न स्यात् होर्मुज़ पोतीयमार्गः। विदेशमन्त्रिणः डॉक्टर एस जयशंकरस्य ईरान देशस्य विदेशमन्त्रिणा अब्बास अराघची इत्यमुना सह पश्चिमैशिया स्थितिषु चर्चा। कतर देशस्य प्रधानमन्त्रिणा अथ संयुक्त अरब अमीरात देशस्य विदेशमन्त्रिणा अपि विहितः असौ संवादः। संघर्षमये वातावरणे भारतस्य नवमः ग्रीन आशा इति तैलवाहकपोतः होर्मुज़ पोतीयमार्गपारं कृत्वा अग्रे वर्धते। अथ अष्टमः ग्रीन सान्वी इति तैलवाहकपोतः 46,000 मीट्रिक टन परिमितं LPG इति वातेन्धनं नीत्वा अद्य प्राप्नुयात् भारतम्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः असमराज्ये अद्य तिस्रः निर्वाचनपराः स्युः जनसभाः। अपरतः राहुल गान्धी पुदुच्चेरी केरलम् इत्यनयोः कुर्यात् निर्वाचनप्रचारम्। अन्यानि दलानि अपि प्रचारे सततं संरतानि सन्ति। खेलवार्तायाम् एशियावर्ति मुष्टिप्रतियोगितायां भारतस्य भद्रतरं प्रदर्शनं प्रवर्तमानम्। मीनाक्षी हुड्डा जैस्मिन् लम्बोरिया इत्येताभ्याम् उपान्त्यचक्रे स्पर्धायै स्थानं सम्प्राप्य नियता पदकप्राप्तिः। साम्प्रतं वार्ताः विस्तरेण। संयुक्तराज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः ईरान देशाय अपशब्दं प्रयुक्तवान्। अथ होर्मुज़ स्ट्रेट् इत्येतस्य विशेषमार्गस्य नैव समुद्घाटनाय तं विरुध्य बृहन् आक्रमणपरां सञ्चेतनां प्रदत्तवान्। असौ उक्तवान् यत् ईरान देशः होर्मुज़ इत्येतं मार्गं नैव उद्घाटयति चेत् तस्य स्थितिः अभद्रां करिष्यामः। एतेन सममेव ट्रम्प इत्येषः ईरान देशे ऊर्जा संयन्त्राणि सेतुबन्धानि अपि आलक्ष्य आक्रमणार्थं कथितवान्। तत्रैव निजवक्तव्यस्य कतिचित् होरानन्तरम् एव ईरान देशमालक्ष्य आक्रमणपरायाः समयसीमायाः समेधनस्य अपि संकेतम् असौ प्रकाशितवान्। तत्रैव डोनाल्ड ट्रम्प अद्य अर्थात् सोमवासरे ईस्टर्न टाइम इत्येतस्य अनुसारम् अपराह्ने 1:00 सञ्चारसमुपवेशनं कुर्यात्। इयं सञ्चारवार्ता भारतीयसमयानुसारं मंगलवासरे रात्रौ 10:30 भविष्यति। एतस्मिन् वार्ताक्रमे असौ ओवल इति कार्यालये सशस्त्रबलस्य अधिकारिणः अपि स्यात्। एतस्मिन् सन्दर्भे पश्चिमैशिया क्षेत्रे प्रवर्तमाने संघर्षकाले एव विदेशमन्त्रिणः डॉक्टर एस जयशंकरस्य ईरान देशस्य विदेशमन्त्रिणा अब्बास अराघची इत्यमुना सह पश्चिमैशिया स्थितिषु चर्चा अभवत्। आभ्यां द्विपक्षीयसम्बन्धैः सह क्षेत्रीये अन्ताराष्ट्रिये च घटनाक्रमे अपि चर्चा विहिता। एतेन सहैव डॉक्टर जयशंकरेण कतर देशस्य प्रधानमन्त्रिणा शेख मोहम्मद बिन अब्दुल रहमान बिन जलसीम अल्थानी इत्यमुना अथ संयुक्त अरब अमीरात देशस्य विदेशमन्त्रिणा शेख अब्दुल्ला बिन जायद अल नाह्यान इत्यमुना समम् अपि विहितः संवादः। तत्रैव संघर्षमये वातावरणे भारतस्य नवमः ग्रीन आशा इति तैलवाहकपोतः 20,000 मीट्रिक टन परिमितं LPG इति वातेन्धनं नीत्वा होर्मुज़ पोतीयमार्गं पारं कृत्वा अग्रे वर्धते। अथ अष्टमः ग्रीन सान्वी इति तैलवाहकपोतः 6,400 मीट्रिक टन परिमितं LPG इति वातेन्धनं नीत्वा अद्य भारतं प्राप्नुयात्।
प्रधानमन्त्रिणः नरेन्द्रमोदिनः असमराज्ये अद्य तिस्रः विधानसभानिर्वाचनपराः तत्र जनसभाः स्युः। एतेषु बारपेटा, हुजाई, डिब्रूगढ़ स्थानेषु प्रधानमन्त्री जनसभाः सम्बोधयेत्। तत्रैव पञ्चप्रदेशेषु निर्वाचनप्रचाराभियानं चरमस्तरे अस्ति। अत्र क्रमे प्रधानमन्त्री नरेन्द्रमोदी पश्चिमबङ्गालराज्यस्य कूचबिहार जनपदे भाजपादलाय प्रचाराभियानस्य आरम्भं विहितवान्। असौ कूचबिहारस्य रासमेला प्राङ्गणे तत्र कूचबिहार जनपदे 8 आसन्देभ्यः, अलीपुरद्वार जनपदे 5 आसन्देभ्यः निर्वाचनरणाय सिद्धेभ्यः भाजपादलस्य प्रत्याशिभ्यः समर्थनं प्रदातुं प्रचारं विहितवान्। राज्ये चरणद्वये एप्रिल मासस्य 23-29 दिनाङ्कयोः मतदानं नियतमस्ति। तत्र प्रधानमन्त्री स्वसम्बोधने ममता बैनर्जी इत्येतस्याः नेतृत्वे तृणमूल प्रशासनस्य कुशासनं वचोभिः साक्षात् प्रहृतवान्। तावत् प्रधानमन्त्रिणा एतस्मिन् निर्वाचने पश्चिमबङ्गालराज्ये भाजपादलस्य महाविजयस्य निश्चयत्वम् अपि उक्तवान्। तत्रैव केरलं राज्ये अपि आयोजयिष्यमाणं निर्वाचनम् अभिलक्ष्य प्रचाराभियानं प्रबलतया जायमानमस्ति। भाजपादलस्य वरिष्ठः नेता गृहमन्त्री अमितशाहः तत्र कोझिकोड विधानसभा क्षेत्रे मार्गीय प्रदर्शनं विहितवान्, यत्र बृहन् संख्याकाः जनाः दृष्टिम् आगताः। अतः पृथक् असौ एर्णाकुलम् इत्यत्र स्थले अपि जनसभां सम्बोधितवान्। अनेन सहैव तिरुवनन्तपुरम् इत्यत्र अपि जनसभां सम्बोध्य स्वदलप्रत्याशिभ्यः मतदानाय जनेभ्यः गृहमन्त्री अभ्यर्थितवान्। अथापि केरलं राज्यस्य यात्रावसाने अमितशाहः तिरुवनन्तपुरम् इत्यस्य थम्पानूर् इत्यत्रापि भाजपा इति दलस्य पदाधिकारिभिः सम्मेलनम् अपि विहितवान्। अपरतः राहुल गान्धिः पुदुच्चेरी केरलम् इत्यनयोः निर्वाचनप्रचारं कुर्यात्। अन्यानि दलानि अपि तत्र राज्ये प्रचारे सततं संरतानि सन्ति। दिल्ली स्थिते भारतमण्डपम् इत्यत्र ग्लोबल कॉन्फ्रेंस ऑफ मेडिटेशन लीडर्स इत्येतस्य कार्यक्रमस्य गतदिने अर्थात् रविवासरे समापनम् अभवत्। दिनत्रयं यावत् आयोजितस्य एतस्य कार्यक्रमस्य समापनसत्रे उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः, आचार्य चिदानन्द सरस्वती सन्निभाः अनेके गणमान्याः सहभागितां समाचरितवन्तः। अत्र क्रमे मानसिकान्तरिकशान्तिं, समग्रजीवनशैलीम् अथ वैश्विकशान्तिम् अभिलक्ष्य चर्चा समाचरिता। सममेव प्राशासनिक, स्वास्थ्य, शिक्षा क्षेत्राणि समेत्य निगमितक्षेत्रेषु अपि ध्यानं प्रोत्साहयितुं चर्चा जाता। अत्रान्तरे उपराष्ट्रपतिः कथितवान् यत् आत्मपरिवर्तनेन अथ आत्मनिरीक्षणेन एव वयं निजजीवनं परिवर्तितुं शक्नुमः। एतस्मिन् दिशि ध्यानं महत्त्वपूर्णमस्ति, यद्धि आत्मशक्तेः अभिज्ञाने एतस्य विकासे च सहायकं भवति। Every coin got its own two sides. Even the worst speaker also can give you one very special message. That is where our consciousness, in reshaping ourselves, introspecting our own inside, all these things can happen. And meditation is one instrument that enlightens everybody. केषुचित् राज्येषु अतिवृष्टिभिः, करकवृष्टिभिः, निहारपातेन च शस्येभ्यः हानिः जायते इति कृषकाणां समस्यां निध्याय केन्द्रीय कृषि कृषक कल्याण ग्रामीण विकास मन्त्री शिवराज सिंह चौहानः संज्ञानं गृहीतवान्। एतदनु कृषिमन्त्रालयस्य अधिकारिभिः शस्यक्षतेः समीक्षां विधातुम् अथ सम्बद्धराज्यानाम् अधिकारिभिः समं सम्पर्कं कृत्वा विवरणम् एकत्रीकर्तुं निर्देशान् दत्तवान्। कृषिमन्त्री कृषकान् आश्वासयत् यत् चिन्ता मा अस्तु, एतस्मिन् संकटकाले मोदी प्रशासनं कृषकैः सार्धमस्ति।
तमिलनाडुराज्ये आयोजयिष्यमाणे निर्वाचनप्रचारकाले राष्ट्रियशिक्षानीतेः त्रिभाषास्तरीयप्रारूपम् आदाय राजनीतिकः विवादः आरब्धः अस्ति। तत्र तावत् एम्.के. स्टालिन् इत्यसौ उक्तवान् यत् इयं नीतिः हिन्दीभाषायाः बलेन आधातुं प्रयत्नमात्रमेव अस्ति। अनया तमिळसदृशीभ्यः क्षेत्रीयभाषाभ्यः हानिः भवेत् इति। एतदेव निध्याय केन्द्रीय शिक्षा मंत्री धर्मेन्द्र प्रधानः एवं विधान आरोपान् निरसन् उक्तवान् यत् शिक्षानीतिः त्रिभाषा प्रशिक्षणं संवर्धयति, न तु कामपि भाषाम् आरोपयति। एवं प्रकारेण उभयोः नेत्रोः मध्ये सामाजिकसञ्चारपटले भूयमानविवादेन शिक्षानीतौ पुनः राजनीतिकः विवादः च तीव्रतया वर्धितः अस्ति। सिक्किम राज्यस्य मंगन जनपदे भूस्खलनकारणात् तारुंचू सेतोः समीपं मार्गध्वंसः जातः। तत्रैव राज्यस्य लाचेन इत्यत्र अवरुद्धेभ्यः 800 पर्यटकेभ्यः तत्र संरक्षणादिपरं कार्यम् अद्य आरभेत इत्यवधेयम्। खेलवार्तायाम् एशियावर्ती मुष्टिप्रतियोगितायां भारतस्य भद्रतरं प्रदर्शनं प्रवर्तमानमस्ति। एतस्यां प्रतियोगितायां मीनाक्षी हुड्डा, जैस्मिन् लम्बोरिया इत्येताभ्याम् उपान्त्यचक्रस्पर्धायै स्थानं सम्प्राप्य पदकप्राप्तिः नियता अस्ति। एतेन सहैव एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।